ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तो वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सुतां तदीयां सुरभे कृत्वा प्रतिनिधिं शुचिः। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः। आराधय सपत्नीकः प्रीता कामदुघा हि सा। आराधय सपत्नीकः प्रीता कामदुघा हि सा। आराधय सपत्नीकः प्रीता कामदुघा हि सा। सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः। आराधय सपत्नीकः प्रीता कामदुघा हि सा। आराधय आराधय कम आराध कः त्वम् इति अर्थः। कः आराधय सपत्नीकः सपत्नीकः आराधय। शुद्धः शुचिः सपत्नीकः आराधय। काम सुतां कथं भूतां तदीयां कस्याः सुरभेः किं कृत्वा प्रतिनिधिं कृत्वा तस्याः सुरभेः सुतां तदीयां सुतां प्रतिनिधिं कृत्वा शुचिः सपत्नीकः आराधय। हि सा प्रीता सती कामदुघा भवति। सा प्रीता सती कामदुघा भवति। जी उन्नूराटी फुल अन्वयं सुरभेः तदीयां सुरभेः सुतां सुरभेः तदीयां सुतां नास्तु तदीयां सुरभेः तदीयां सुतां सुरभेः प्रतिनिधिं कृत्वा शुचिः सपत्नीकः आराधय। हि सा प्रीता सति कामदुघा भवति। सूर्य तदीयां सुतां सुरभेः प्रतिनिधिं कृत्वा शुचिः सपत्नीकः आराधय। हि सा प्रीता सति कामदुघा भवति। प्रीता सती कामदुघा भवति। तर्हि तदीयां नाम तदीया पूर्वमुक्तं यत् सुरभिः तु इदानीम् अत्र नास्ति पाताललोके अस्ति इति उक्तम्। अतः इदानीं तदीयां सुरभेः या सुता इयं या अस्ति मत्सकाशे तां सुरभेः प्रतिनिधिं कृत्वा प्रतिनिधिः नाम ज्ञायते व्हाट इज प्रतिनिधि representative. So you are not having if the prime minister cannot come, he will send his representative. So whatever he speaks, it is meant that the prime minister himself is speaking. That is what is representation, right? Right. Tarihi
So if you are representing India, if the foreign minister is representing India, whatever foreign minister speaks is what India speaks. Right? तर्हि अत्रापि सुरभेः प्रतिनिधिं कृत्वा इदानीं सुरभेः किं पुत्रीं सुरभिप्रतिनिधि तथा सुरभेः प्रतिनिधिं कृत्वा शुचिः शुद्धः सपत्नीकः सपत्नीकः नाम पत्न्या सह with your wife शुद्धः being purified आराधय. So worship her daughter as the representative of Surabhi herself. After worshipping, because yasmat karanat sa tushta sati iyam ya suta asti, Surabhehe suta, the daughter of Surabhi, if she is pleased, sa prita sati kamadugha bhavati. Kamadugha nama she will fulfill all your desires. Kaman dogdhi. Dogdhi nama milking. So what is milking your desires is actually realizing your desires. If you want milk, you milk. Right? If you want milk, you milk. So first milk is a noun and the second milk is verb. So similarly, whatever your desires, they will be fulfilled if she actually is what you call pleased. So therefore, aradhaya. सुताम आकारांत स्त्रीलिंग सुता शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं तदीयाम आकारांत स्त्रीलिंग तदीया शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं सुरभेः इकारांत स्त्रीलिंग सुरभि शब्दस्य षष्ठी विभक्ति बहु एकवचनान्तं रूपं कृत्वा त्वान्त प्रत्ययान्त अव्यय प्रतिनिधिं इकारांत स्त्रीलिंग प्रतिनिधि शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं प्रतिनिधि could be pullinga also, we'll see. शुचि इकारांत पुंलिंग शुचि शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं आराधय आंग इत्युपसर्गपूर्वक राध धातुः राध अवसर्गेव किमपि भवति एल्सि राध धातुः लोटि मध्यमपुरुष एकवचनान्तं रूपं लोटि मध्यमपुरुष एकवचनान्तं रूपं सपत्नीकः अकारान्त पुंलिंग सपत्नीक शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं प्रीता आकारांत स्त्रीलिंग प्रीता शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं कामदुघा आकारांत स्त्रीलिंग कामदुघा शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं हि अव्ययपदं सा दकारांत स्त्रीलिंग तच्छब्दस्य प्रथमा विभक्ति एकवचनान्तं सपत्नीकः पत्न्या सह वर्तत इति सपत्नीकः बहुव्रीहि सह पूर्वपद बहुव्रीहि कामान् दोग्धीति कामदुघा अथवा कामानां दुघा कामदुघा both can be recite the shloka सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा इति वादिन एवास्य होतुराहुति आहुति साधनम् इति वादिन एवास्य होतुराहुति साधनम् इति वादिन एवास्य होतुराहुति साधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात् इति वादिनः एव अस्य होतुः आहुति साधनम् अनिन्द्या नन्दिनी नाम धेनुः
वृते अववृत् आववृते आववृत् वनात् आववृते आववृत् आववृते नाम प्रत्यागता केम बैक का आववृते का आववृते नंदिनी नाम धेनुः कथं भूता सा कथं भूता सा अनिमन्द्या अनिन्द्या सारी अनिन्द्या सारी अनिन्द्या नंदिनी किम किम आसीत् धेनुः आहुति साधनम् आहुति साधनम् कस्य आहुति साधनम् होतुः अस्य आहुति साधनम् अस्य कथं भूतस्य होतुः कथं भूतः पुनः कथं भूतस्य पुनः होतुः वादिनः तस्मात् आवृते वनात् आवृत् इति वादिनः एव अस्य होतुः आहुति साधनम् अनिन्द्या नंदिनी नाम धेनुः वनात् आववृते तो इति वादिनः एव वादिनः नाम वदतः एव as he was speaking like this to worship the daughter of Surabhi अस्य होतुः अयं होता खलु होता नाम कः यः होमं करोति सः होता कः वशिष्ठः एव अस्य होतुः वशिष्ठस्य आहुतिसाधनं नाम आहुतेः किमपेक्षते आज्यम् अपेक्षते आज्यं नाम घी आहुतिः नाम वाट एवर इज नीडेड एज हविर द्रव्य इन होम इट कैन बी कॉल्ड एज आहुति so you use milk curd ghee whatever anything and everything from cow right ततः आहुति साधनम् आहुतेः यत् साधनीभूतं का धेनुः नाम यं गौः का सा तस्याः नाम नन्दिनी अनन्तरं सा कथमस्ति सा अनिन्द्या अस्ति नाम निन्दितुम् अयोग्या अगर्हरि नाम तस्याः किमपि दर्शनेन लोपः एव न दृश्यते so she is very beautiful there will be some cows which may not be beautiful at times which may have not have proper limbs not proper horns so they don't give the whole picture right but there will be certain cows by seeing them you fall in love with them right they will be very beautiful so therefore she is also Anindya tatra Anindya sadhenuh vanat avavrite so she came back from the forest इति अव्ययपदं वादिनः अकारान्त पुंलिंग इति अव्ययम् वादिनः नकारान्त पुंलिंग वादिन् शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपम् एव अव्ययपदम् अस्य अस्य इदं शब्दस्य मकारान्त पुंलिंग इदं शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं होतृ ऋकारान्त पुंलिंग होतृ शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपम् आहुति साधनम् अकारान्त नपुंसकलिंग आहुति साधन शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् अनिमन्द्या आकारान्त स्त्रीलिंग अनिन्द्या शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं नन्दिनी ईकारान्त स्त्रीलिंग नन्दिनी शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं नाम नकारान्त नपुंसकलिंग नामन् शब्दस्य
नकारान्त नपुंसकलिंग नामन् शब्दस्य संबोधनं प्रथमा विभक्ति एकवचनान्तं रूपं धेनुः उकारान्त स्त्रीलिंग धेनु शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपम् आववृते सो आङ् इत्युपसर्गपूर्वक वृतुवर्तने इति धातोः लिटि प्रथमपुरुष एकवचनान्तं ववृते ववृताते ववृते लिटि प्रथमपुरुष एकवचनं वनात् अकारान्त नपुंसकलिंग वनशब्दस्य पंचमी विभक्ति एकवचनान्तं रूपम् अनन्तरम् अयम् अत्र अन्यः अपि विशेषः अस्ति यदा सः वदन् आसीत् सा आगता. So he was actually telling about the person and the person is coming, so you say what? Shatayusham. Right? So this is one kind of which is called as shakunam. यदि कार्यसिद्धिर्भवति भवति इति कथं ज्ञायते भविष्यति इत्युक्तौ यस्य विषये वयं चिन्तयामः सः यदि अस्माकं किं तदा एव यदि सः विषयः यदि आगच्छति. So he was talking about the daughter of Dhenu, Surabhi, then Surabhi came, so therefore it also actually showcases, it symbolizes the fulfillment of the desire. अव्याक्षेपः भविष्यन्त्याः कार्यसिद्धेर्हि लक्षणम्. आहुति साधनम् आहुतेः साधनं षष्ठी तत्पुरुष न निन्द्या अनिन्द्या नै तत्पुरुष. Once recite this shloka. इति वादिन एवास्य होतुराहुति साधनम् अनिन्द्या नन्दिनी नाम धेनुराववृते वनात्.